ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। सत्यलक्ष्मी नमस्तुभ्यं नित्यकल्याणदायिनी क्षेमं देहि वरं देहि साम्राज्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं सत्यलक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। सत्यलक्ष्मी नमस्तुभ्यं नित्यकल्याणदायिनी क्षेमं देहि वरं देहि साम्राज्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं सत्यलक्ष्म्यै नमः।